हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ओम् ध्यानम् आपातालनभस्तलान्तभुवनब्रह्माण्डमाविस्फुरत् ज्योतिस्पाटिकलिङ्गमौळिविलसत्पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतमेकमीशमनिशं रुद्रानुवाकाञ्जपन् ध्यायेदीप्सितसिद्धये ध्रुवपदौ विप्रोऽभिषिञ्चेच्छिवम् ब्रह्माण्डव्याप्तदेहाभसितहिमरुचा भासमाना भुजङ्गैः कण्ठे कालाः कपर्दाः कलितशशिकलाश्चण्ड कोदण्डहस्ताः त्र्यक्षा रुद्राक्षमालासु ललितवपुषाम्भवामूर्तिभेदाः रुद्रश्रीरुद्रसूक्तप्रकटितविभवानः प्रयच्छन्तु सौख्यम्। हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ओम् हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ఓం శ్రీరుద్ర నమకము మొదటి అనువాకం. ఓం నమో భగవతే రుద్రాయ. ఓం నమస్తే రుద్రమన్యవభూతోత ఇషవే నమః. నమస్తే అస్తు ధన్వనే బాహుభ్యాముత తే నమః. यात इषु शिवतमा शिवं बभूव ते तनुः शिवा शरव्यायातवतया नो रुद्रमृडय. या ते रुद्र शिवा तनूरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशन्ताभिचाकशीः. यामिषुं गिरिशन्तहस्ते बिभर्ष्य स्तवे शिवाङ्गिरित्रतां कुरु माहि पुंसीः पुरुषं जगत्. शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत्. अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहिगुश्च सर्वान् जम्भयन्त् सर्वाश्च यातु धान्यः. असौ यस्ताम्रो अरुणभूत बभ्रुः मङ्गलः ये चेमागुं रुद्रा अभितो दिक्षु श्रिता सहस्रशो वैशागुं हेड ईमहे. असौ यो वसर्पति नीलग्रीवो विलोहितः भूतैनं गोपा अदृशन्न दृशन्नु दहार्यः. भूतैनं विश्वा भूतानि सदृष्टो मृडयातिनः. नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वा दोहन्तेभ्यो करन्नमः. प्रमुञ्च धन्वनस्त्वमुभयोरात्रियोज्याम् याश्च ते हस्त इषवः पराता भगवो वप. अवतत्यधनुस्त्वगुं सहस्राक्षशतेषु धे निशीर्य शल्यानां मुखा शिवो नः सुमना भव. विज्यन्धनुः कपर्दिनो विशल्यो बाणवागुंहुत अनेशन्नस्येषव आभुरस्य निषङ्गतिः. या ते हेतिर्मीढुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज. नमस्ते
अस्त्वायुधायानातताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो य इषुधिस्तवारे अस्मन्निधेहितम् शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ओम् हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ओम् नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः स्वस्तिञ्जराय त्विषीमते पथीनां पतये नमो नमो बब्लुषाय विव्याधिने नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तताविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः। हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ओम् हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ओम् శ్రీరుద్ర నమకము మూడవ అనువాకం. నమః సహమానాయ నివ్యాధిన ఆవ్యాధినీనాం పతయే నమో నమః కకుభాయ నిషంగిణే స్థేనానాం పతయే నమో నమో నిషంగిణ इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृकाविभ्यो जिघागुंसद्भ्यो मुष्णताम् पतये नमो नमोऽस्तिमद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानाम् पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानाम् पतये नमो नमः इषुमध्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः
सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः। हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ओम्। हरिः ओम् श्रीगुरुभ्यो नमः. हरिः ఓం. శ్రీరుద్ర నమకము 4వ అనువాకం. నమ ఆవ్యాధినీభ్యో వివిధ్యంతిభ్యశ్చ వో నమో నమః. ఉగణాభ్యస్తృగుం హతిభ్యశ్చ వో నమో నమో. घृत्सेभ्यो घृत्सपतिभ्यश्च वो नमो नमो. व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो. गणेभ्यो गणपतिभ्यश्च वो नमो नमो. विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो. महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो. रथिभ्यो रथेभ्यश्च वो नमो नमो. रथेभ्यो रथपतिभ्यश्च वो नमो नमः. सेनाभ्यः सेनानिभ्यश्च वो नमो नमः. क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमः. स्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः. कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः. पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः. ईशुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो. मृगयुभ्यश्वनिभ्यश्च वो नमो नमः. श्वभ्यश्वपतिभ्यश्च वो नमः. हरिः ओम् श्रीगुरुभ्यो नमः. हरिः ओम्. हरिः ओम् श्रीगुरुभ्यो नमः. हरिः ओम्. శ్రీరుద్ర నమకము 5వ అనువాకము. నమో భవాయ చ రుద్రాయ చ నమః శర్వాయ చ పశుపతయే చ. నమో నీలగ్రీవాయ చ శితికంఠాయ చ నమః కపర్దినే చవ్యుక్తకేశాయ చ. नमः सहस्राक्षाय च शतधन्वने च. नमो गिरिशाय च शिपिविष्टाय च. नमो मेधुष्टमाय चेषुमते च. नमो ह्रस्वाय च वामनाय च. नमो बृहते च वर्षीयसे च. नमो वृद्धाय च संवृध्वने च. नमो अग्र्याय च प्रथमाय च. नमः आशवे चाजिराय च. नमः शीघ्रियाय च श्रीभ्याय च. नमः ऊर्ण्याय चावस्वन्याय च. नमः स्रोतस्याय च द्वीप्याय च. हरिः ओम् श्रीगुरुभ्यो नमः. हरिः ओम्. हरिः ओम् श्रीगुरुभ्यो नमः. हरिः ओम्. శ్రీరుద్ర నమకము 6, 7 అనువాకాలు. నమో జ్యేష్ఠాయ చ కనిష్ఠాయ చ. నమః పూర్వజాయ చాపరజాయ చ. नमो मध्यमाय चापगल्भाय च. नमो जघन्याय च बुध्नियाय च. नमः सोऽभ्याय च प्रतिसर्याय च. नमो याम्याय च क्षेम्याय च.
नम उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आसुषेनाय चाशुरथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरूथिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो च प्रहिताय च नमो निषङ्गिने चेषु धीमते च नमस्तीक्ष्णेशवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्रियाय च तप्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च हरिः वो हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीत्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः षष्ठ्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च हरिः ओम् श्रीगुरुभ्यो नमः हरिः ओम् हरिः ओम् श्रीगुरुभ्यो नमः हरिः ओम् श्रीरुद्र नमकमु 9వ అనువాకం नम इरिण्याय च प्रपथ्याय च नमः किगुंशीलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागं सव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमोपगुरमाणाय चाभिघ्नते च नमः आखिदते च प्रखिदते च नमो वक्किरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः हरिः ओम् श्रीगुरुभ्यो नमः
హరి ఓం. శ్రీరుద్ర నమకము పదవ అనువాకము. ద్రాపే అంధసస్పతే దరిద్రన్నీలలోహిత ఏషాం పురుషాణాం ఏషాం పశూనాం మాభేర్మా రోమో ఏషాం కించనామమత్ या ते रुद्र शिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजितया नो मृडजीवसे इमागुं रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिम् यथा न शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्कृधि क्षयद्वीराय नमसा विधेमते यच्चञ्चयोश्च मनुराय चेपिता तदश्यामत्तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितम् मानो वधिः पितरं मोत मातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषिमानो गोषुमानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितो वधिर्भविष्मन्तो नमसा विधेमते आराते कोग्नभूतपूरुषग्ने क्षयद्वीराय सुं नमस्मे ते अस्तु रक्षा च नो अधि च देव ब्रूह्यथा च न शर्म यच्चद्विबर्हाः स्तुहि श्रुतं गर्तसदयुवानं मृगन्न भीममुपहर्तृमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते वपन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरा मघवद्भ्यस्तनुष्व मीढ्वस्तोकायतनयाय मृडय मीढुष्टमशिवतमः शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्युं वसान आचर पिनाकं बिभ्रदागहि विकिरीत विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोन्यमस्मन्नि वपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीन मुखाकृधि हरिः ओं श्रीगुरुभ्यो नमः हरिः ओं हरिः ओं श्रीगुरुभ्यो नमः हरिः ओं శ్రీరుద్ర నమకము 11వ అనువాకం. సహస్రాణి సహస్రశో యే రుద్రా అధిభూమ్యాం తేషాగుం సహస్రయోజనే వధన్వాని తన్మసి अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाशितिकण्ठा शर्वा अधः क्षमाचराः नीलग्रीवाशितिकण्ठा दिवगो
रुद्रा उपश्रिताः ये वृक्षेषु स्वस्पिञ्जरानीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथां पथिरक्षय ऐलभृदाय व्युधः ये तीर्थानि प्रचरन्ति श्रुकावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यायेऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणादश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यन्द्विष्मो यश्च नो द्वेष्टितं वोजम्भे दधामि ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीय मामृतात् यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वाभुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हि यस्विषु सुधन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वामहे मनसाय रुद्रन् नमोऽभिर्देवमसुरन्दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्शनः ये ते सहस्रमयुतं पाशामृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ